अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम् त्यागस्य च ऋषिकेश पृथक् केशिनिषूदन। श्रीभगवानुवाच काम्यानां कर्माणां न्यासं सन्न्यासं कवयो विदु सर्वकर्मफलत्यागं प्राहुस्त्यागं द्विचक्षण। त्याज्यं दोषवत् इति एके कर्म प्राहुर्मनीषिणः यज्ञदानतपकर्मणा त्याज्यमिति च आपरे। निश्चयं शृणु मे तत्र त्यागे भरतसत्तमम् त्यागो हि पुरुषव्याघ्र त्रिविध सम्प्रकीर्तितः। यज्ञदानतपकर्मणा त्याज्यं कार्यमेव तत् यज्ञोदानं तपश्च एव पावनानि मनीषिणाम्। एतानि अपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानि इति मे पार्थ निश्चितं मतमुत्तमम्। नियतस्य तु सन्न्यासः कर्मणो न उपपद्यते मोहात् तस्य परित्यागस्य तामस परिकीर्तितः। दुःखमिति एव यत्कर्म कायक्लेशभयात् त्यज्येत् सा कृत्वा राजसं त्यागं न एव त्यागफलं लभेत्। कार्यमिति एव यत्कर्म नियतं क्रियते अर्जुन सङ्गं त्यक्त्वा फलं च एव स त्यागसात्विको मतः। न द्वेष्टि अकुशलं कर्म कुशले नानुषज्यते त्यागी सत्त्वं समाविष्टो मेधावी छिन्न संशय। न हि देहभृता शक्यं त्यक्तुं कर्माणि अशेषतः यस्तु कर्मफलत्यागी स त्यागी इति अभिधीयते। अनिष्टम् इष्टं मिश्रं च त्रिविधं कर्मणः फलं भवति अत्यागिनां प्रेत्य न तु सन्न्यासिनां कवचित्। पञ्च एतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम्। अधिष्ठानं तथा कर्ता करणं च पृथक्विधं विविधांश्च पृथक् चेष्टा दैवं च एव यत्र पञ्चमम्। शरीरवाङ्मनोभिर्यत्कर्म प्रारभते नर न्याय्यं वा विपरीतं वा पञ्च एतस्य हेतवः। तत्र एवं सति कर्तारम् आत्मानं केवलं तु यः पश्यति अकृतबुद्धिः तत्त्वात् न स पश्यति दुर्मति। यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि सा इमां लोकान् नाहन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदन करणं कर्म कर्ते इति त्रिविध कर्म संग्रह। ज्ञानं कर्म च कर्ता च त्रिधा एव गुणभेदतः प्रोच्यते गुणसंख्याने यथावत् शृणु तानि अपि। सर्वभूतेषु येन एकं भावम् अव्ययम् ईक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम्। पृथक् तत्त्वेन तु यज्ञानं नानाभावान् पृथक्विधान् वेति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम्। यत् तु कृत्सन्वत्तेकस्मिन् कार्ये सक्तम् अहेतुकम् अतत्त्व अर्थवत् अल्पं च तत् तामस उदाहृतम्। नियतं सङ्गरहितं रागद्वेषतः कृतम् अफलप्रेप्सुना कर्म यत् तत् सात्विकम् उच्यते। यत् तु कामेप्सुना कर्म स अहङ्कारेण वा पुनः क्रियते बहुलासायां तत् राजसम् उदाहृतम्। अनुबन्धनं क्षयं हिंसाम् अनवेक्ष्य च पौरुषम् मोहात् आरभ्यते कर्म यत् तामस उच्यते। मुक्तसङ्गो अनहंवादी धृत्युत्साह सम्मान्वितः सिद्धि असिद्धयो निर्विकार कर्ता सात्विक उच्यते। रागी कर्मफल प्रेप्सुर्लब्धो हिंसात्मको अशुचि हर्षशोकान्वितः कर्ता राजसः प्रकीर्तितः। युक्तः प्राकृतः स्तब्धः शठो अनिष्कृतो आलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते। बुद्धेरभेदं धृतश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानम् अशेषेण पृथक् तत्त्वेन धनञ्जय। प्रवृत्तिं च निवृत्तिं च कार्यकार्ये भयाभये बन्धं मोक्षं च यावेति बुद्धिः सा पार्थ सात्विकी। यया धर्मम् अधर्मं च कार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी। अधर्मं धर्म इति या मन्यते तामसे आवृता सर्वे अर्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी। धृत्या यया धार्यते मन प्राणेन्द्रियक्रिया
योगेन व्यभिचारिण्या धृति सा पार्थ सात्विकी यया तु धर्म कामर्थान् धृत्या धार्यते अर्जुन प्रसंगेन फलाकांक्षी धृति सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुच्यति दुर्मेधा धृति सा पार्थ तामसी सुखं तु इदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासात् रमते यत्र दुःखान्तं च निगच्छति यत्तत् अग्रे विषमिव प्रमाणे अमृतोपमम् तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजम् विषयेन्द्रियसंयोगात् तत् अग्रे अमृतोपमम् परिणामे विषमिव तत्सुखं राजसं संवृतम् यत् अग्रे च अनुबन्धे च सुखं मोहनम् आत्मनम् निद्रालस्य प्रमादोत्तथं तत् तामस उदाहृतं न तत् अस्ति पृथ्व्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिर्जैर्मुक्तं यत् एभिः स्यात् त्रिभिः गुणैः ब्राह्मण क्षत्रिय विषाम शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभाव प्रभवैर्गुणैः शमो दमस्तपः शौचं क्षान्तिरार्जमेव च ज्ञानं विज्ञानम् आस्तिक्यं ब्रह्म कर्म स्वभावजम् शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे च अपलायनम् दानम् ईश्वरभावश्च क्षात्रं कर्म स्वभावजम् कृषि गौरक्ष वाणिज्यं वैश्य कर्म स्वभावजम् परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम् स्व कर्मण्यभिरत संसिद्धि लभते नर स्वकर्म निरतः सिद्धि यथा विन्दति तच्छृणु यत्प्रवृत्ति भूतानां येन सर्वम् इदं ततं स्वकर्मणा तम् अभ्यरच्य सिद्धिं विन्दति मानव श्रेयान् सर्वधर्मो विगुणः परधर्मा स्वनुतिष्ठितात् स्वभावनियतं कर्म कुर्वान् आप्नोति किल्बिषम् सहजं कर्म कौन्तेय स दोषम् अपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेन अग्निरेव आवृता आसक्त बुद्धि सर्वत्र जितात्मा विगतस्पृहः नश्य कर्म सिद्धिं परमां संन्यासेन अधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथा आप्नोति निबोध मे समासेन एव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्धया विशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयानस्त्यक्त्वा रागद्वेषो विदुष्य च विविक्तसेवी लघ्वांशी यत् वाक्काय मानस ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममं शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतः प्रसन्न आत्मा न शोचति न काङ्क्षति सम्मः सर्वेषु भूतेषु मद्भक्तिं लभते पराम् भक्तया मामभिजानाति यावन्यश्च अस्मि तत्त्वतः ततो माम तत्त्वतो ज्ञात्वा विशते तद् अनन्तरम् सर्वकर्माण्यपि सदा कुर्वाणो मद्व्ययाप्स्य मत्प्रसादात् वाप्नोति शाश्वतं पदम् अव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगम् उपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चेत् त्वम् अहङ्कारात् नाशुष्यसि विनङ्क्ष्यसि यत् अहङ्कारम् आश्रित्य नायो यत्स्य इति मन्यसे मिथ्य एषः व्यवसाय अस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजनेन कौन्तेय निबद्धः स्वेन कर्मणा कर्तुं नाइष्यसि यद्मोहात् करिष्यसि अवशोऽपि ततः ईश्वरः सर्वभूतानां हृतदेशे अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ स्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानम् आख्यातं गुह्यात् गुह्यतरं मया
विमृश्य एतत् अशेषेण यत् इष्यसि तथा कुरु। सर्वगुह्यतं भूय शृणु मे परमं वच। इष्टोऽसि मे दृढमति ततो वक्ष्यामि ते हितम्। मन्मना भव मद्भक्तो मध्याजी माम नमस्कुरु। मामेव यष्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज। अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुच। इदं ते न तपस्काय न भक्ताय कदाचन, न च अशुश्रुषवे वाच्यं न च मां य अभिसूयति। य इदं परमं गुह्यं मद्भक्तेषु अभिधायस्ति। भक्तिं मयि पराम कृत्वा मामेव इष्यति असंशय। न च तस्मात् मनुष्येषु कश्चित् मे प्रियकृतं भविता न च मे तस्मात् अन्यप्रियतरो भुवि। अध्ययिष्यते च य इमं धर्मयं संवादयावयो। ज्ञानयज्ञेन तेन याः इष्टः स्याम इति मे मतिः। श्रद्धावान् अनुसूयश्च शृणुयात् अपि यो नरः। सोऽपि मुक्तशुभान् लोकान् प्राप्नुयात् पुण्यकर्मणां। कच्चित् एतत् श्रुतं पार्थ तव्यैकाग्रेण चेतसा। कच्चित् ज्ञानसम्मोह प्रनष्टस्ते धनञ्जय। अर्जुनोवाच नष्टो मोह संवृत्तिर्लब्धा तव प्रसादात् मया अच्युत। स्थितोऽस्मि गतसन्देह करिष्ये वचनं तव। सञ्जय उवाच इति अहं वासुदेवस्य पार्थस्य च महात्मनः संवाद इवामशोषम् अद्भुतं रोमहर्षणम्। व्यासप्रसादात् श्रुतवान् एतत् गुह्यम् अहं परम्। योगं योगेश्वरात् कृष्णात् साक्षात् कथ्यतः स्वयं। राजन् संसमृत्य संवादम् इमाम अद्भुतम्। केशव अर्जुन्यो पुण्यं हृष्यामि च मुहुर्मुहुः। तच्च संसमृत्य रूपम् अति अद्भुतं हरे। विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धर। तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम।